अथ दशमोऽध्यायः। श्रीभगवानुवाच मयोदितेष्ववहितः स्वधर्मेषु मदाश्रयः वर्णाश्रमकुलाचारमकामात्मा समाचरेत् अन्वीक्षेत विशुद्धात्मा देहिनां विषयात्मनां गुणेषु तत्त्वध्यानेन सर्वारम्भविपर्ययम् सुप्तस्य विषयालोको ध्यायतो वा मनोरथः नानात्मकत्वाद्विफलस्तथा भेदात्मधीर्गुणैः निवृत्तं कर्म सेवेत प्रवृत्तं मत्परस्त्यजेत् जिज्ञासायां संप्रवृत्तो नाद्रियेत् कर्मचोदनां यमानभीक्ष्णं सेवेत नियमान् मत्परः क्वचित् मदभिघ्नं गुरुं शान्तमुपासीत मदात्मकम् अमान्यमत्सरो दक्षो निर्ममो दृढसौहृदः असत्वरोऽर्थजिज्ञासुरनसूयूरमोघवाक् जायापत्यगृहक्षेत्रस्वजनद्रविणादिषु उदासीनः समं पश्यन् सर्वेष्वर्थमिवात्मनः विलक्षणः स्थूलसूक्ष्माद्देहादात्मेक्षिता स्वदृक् यथाग्निर्दारुणो दाह्याद्दाहकोऽन्यः प्रकाशकः निरोधोत्पत्त्यणुबृहन्नानात्वं तत्कृतान् गुणान् अन्तः प्रविष्ट आधत्त एवं देहगुणान् परः योऽसौ गुणैर्विरचितो देहोऽयं पुरुषस्य हि संसारस्तन्निबन्धोऽयं पुंसो विद्याच्छिदात्मनः तस्माज्जिज्ञासयात्मानमात्मस्थं केवलं परं संगम्य निरसेदेतद्वस्तुबुद्धिं यथाक्रमम् आचार्योरणिराद्यः स्यादन्ते वास्युत्तरारणिः तत्सन्धानं प्रवचनं विद्यासन्धिः सुखावहः वैशारदी साति विशुद्धबुद्धिर्धुनोति मायां गुणसम्प्रसूतां गुणाश्च सन्दह्य यदात्ममेतत्स्वयं च शाम्यत्यसमिद्यथाग्निः अथैषां कर्मकर्तॄणां भोक्तॄणां सुखदुःखयोः नानात्वमथ नित्यत्वं लोककालागमात्मनां मन्यसे सर्वभावानां संस्था ह्यौत्पत्तिकी यथा तत्तदाकृतिभेदेन जायते भिद्यते च धीः एवमप्यङ्ग सर्वेषां देहिनां देहयोगतः कालावयवतः सन्ति भावा जन्मादयो सकृत् अत्रापि कर्मणां कर्तुरस्वातन्त्र्यं च लक्ष्यते भोक्तुश्च दुःखसुखयोः कोऽन्वर्थो विवशं भजेत् न देहिनां सुखं किञ्चिद् विद्यते विदुषामपि तथा च दुःखं मूढानां वृथाहङ्करणं परं यदि प्राप्तिं विघातं च जानन्ति सुखदुःखयोः तेऽप्यद्धा न विदुर्योगं मृत्युर्न प्रभवेद्यथा कोऽन्वर्थः सुखयत्येनं कामो वा मृत्युरन्तिके आघातं नीयमानस्य वध्यस्येव न तुष्टिदः श्रुतं च दृष्टवद्दुष्टं स्पर्धासूयात्ययव्ययैः बहवन्तराय कामत्वात् कृषिवच्चापि निष्फलम् अन्तरायैरविहतो यदि धर्मस्वनुष्ठितः तेनापि निर्जितं स्थानं यथा गच्छति तच्छृणु इष्ट्वेह देवता यज्ञैः स्वर्लोकं याति याज्ञिकः भुञ्जीतदेववत्तत्र भोगान् दिव्यान् निजार्जितान् स्वपुण्योपचिते शुभ्रे विमान उपगीयते गन्धर्वैर्विहरन् मध्ये देवीनां हृद्यवेशधृक् स्त्रीभिः कामगयानेन किङ्किणीजालमालिना क्रीडन्न वेदात्मपातं सुराक्रीडेषु निर्वृतः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्यः पतत्यर्वागनिच्छन् कालचालितः यद्यधर्मरतः सङ्गादसतां वा जितेन्द्रियः कामात्मा कृपणो लुब्धः स्त्रैणो भूतविहिंसकः पशून विधिना लभ्य प्रेतभूतगणान् यजन् नरकानवशो जन्तुर्गत्वा यात्युल्बणं तमः कर्माणि दुःखोदर्काणि कुर्वन् देहेन तैः पुनः देहमा भजते तत्र किं सुखं मर्त्यधर्मिणः लोकानां लोकपालानां मद्भयं कल्पजीविनां ब्रह्मणोऽपि भयं मत्तो द्विपरार्धपरायुषः गुणाः सृजन्ति कर्माणि गुणोऽनुसृजते गुणान् जीवस्तु गुणसंयुक्तो भुङ्क्ते कर्मफलान्यसौ यावत् स्याद्गुणवैषम्यं तावन्नानात्वमात्मनः नानात्वमात्मनो यावत् पारतन्त्र्यं तदैव हि
यावदस्या स्वतन्त्रत्वं तावदीश्वरतो भयम् य एतत्समुपासीरंस्ते मुह्यन्ति शुचार्पिताः काल आत्मा गमो लोकः स्वभावो धर्म एव च इति मां बहुधा प्राहुर्गुणव्यतिकरे सति। उद्धव उवाच गुणेषु वर्तमानोऽपि देहजेष्वनपावृतः गुणैर्न बध्यते देहि बध्यते वा कथं विभो कथं वर्तेत विहरेत् कैर्वा ज्ञायेत लक्षणैः किं भुञ्जीतोत विसृजेच्छयितासीत याति वा एतदच्युत मे ब्रूहि प्रश्नं प्रश्नविदाम्बर नित्यमुक्तो नित्यबद्ध एक एवेति मे भ्रमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे भगवदुद्धवसंवादे 10मोऽध्यायः।